ఓం శ్రీ దత్త మమ త్రిమూర్తులు బ్రహ్మ విష్ణు మరియు మహేశ్వరుల అవతారమైన దైవస్వరూపులు దత్త అనే పదానికి సమర్పించిన అనే అర్థం ఉంది త్రిమూర్తులు ఆత్రిమహర్షి మరియు అనసూయ దంపతులకు పుత్రుడి రూపంలో తమను తాము సమర్పించుకున్నారు కనుక అతడికి దత్త అనే పేరు వచ్చింది ఇతడు ఆత్రికుమారుడు కాబట్టి తన పేరు ఆత్రేయ దత్త మంత్రము దత్తాత్రేయ శివం శాంత నీలనిభం ప్రభుం ఆత్మా మాయారతం దేవమవధూతం దిగంబరం భస్మోద్ధూలిత సర్వాంగం జటా జూటం ధరం విభుం चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं शान्तामिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् शान्ता शान्तामिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्माया देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्माया देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गम् दत्तात्रेयं नमाम्यहम् दत्तात्रेयशिवं मिन्द्रनीलनिभं प्रभुम् आत्मायातं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटं धरं विभुम् चतुर्बाहुमुदाराङ्गं दत्तात्रेयं नमाम्यहम् ॐ शान्ति शान्ति शान्तिः